अथ अयोध्याकाण्डः। पातान्मांसरघूत्तमस्त्रिजगतां नेतापि भक्तप्रियः पूतात्मापहि सत्यधर्मनिरतः ताताज्ञया यौवनम् सीताप्याशु यम् अन्वगात् पदसरोजातानुसेवेच्छया प्रीता लक्ष्मण संयुतैत्य भरतो भ्रातापयत्पादुके वीताघे भरते रिपुग्नमिलिते मातामहौको गते नेता पंक्तिरथः समीक्ष्य च तनौ जातां जरां दुर्धरां स्फीतां प्रीतिमलं जनस्य तनये भूतां च कर्तुं पतिं प्रीतात्मामनुतावनेर्यमुचितं सीतापतिं तं भजे। रामं द्राघभिषिच्य विश्रमितुमिच्छामः क्षमं भोजनाः श्रीमत् युष्मदनुज्ञयेति वचनं क्षेमं करं यत्पितुः कामं ते नृपतेर्निशम्य सहसा सीम प्रमोदं ययुः सोमं सूर्यकलाम्बुधे रघुपतिं श्यामं भजे तं विभुम्। श्रीमत्सून्वभिषेक कौतुकी सदः कामं प्रशस्यासु तत्सामग्र्यानयने नियुज्य च गुरु श्यामं समानीययम् रामं तच्छुभमुक्तवन्तमखिला भूमण्डलेशं जनाः आमन्त्र्य सुगृहाण्यगुः प्रमुदिताः रामः समां रक्षतु। याते पौरजने युतेन सचिवैः तातेन चाहूय यः पूते पुष्यदिने करिष्य इति सुख्यातेऽभिषेकं तव भूतेष्टं गदितं निशम्य जननीं एतेन कान्तां वृषं विदेश्यं व्यदितानुजं च मुदितं सीतेश्वरं तं भजे। माराभं समुपेत्ययं नृपगिरा श्रीराज्यकीर्त्याप्तये श्रीराङ्कात्मजया सह व्रतमरं धीराग्रणी कारयन् सूराभोऽभ्युदयं गुरुर्दशरथस्यारात् उपेत्याखिलं वीरार्यस्य तदब्रवीत् कृतमिति श्री राघवः सोवतु। पूतात्मन् यथ निर्गते कुलगुरौ सीता समेतं विनिर्धूतागं युवराजताधिगमने जातादरं सम्पदाम् दातारं विहितोपवासमखिलत्रातारमाकर्ण्ययम् प्रीताः पौरजनाः बभूवुः अधिकं पातात्समां राघवः श्रुत्वा यच्छुभमस्पदं जनमुदां धृत्वा रुषं मन्थरा गत्वारं भरतस्य मातुरवदन् नत्वा विभेत्तुं मनः तत्त्वाकर्ण्य यदा धृताति मुदिता सत्वा शयास्या स्तुतिं कृत्वा साभरणं ददौ रघुपतिश्चित्वा भवं सोवतु। रुष्टासाभरणं निरस्य निखिला निष्ठामलं दुर्धिया जुष्टा यद्गुणवर्णनैकनिरतं दुष्टा मनोमन्थरा तुष्टाया भरतस्य मातुरदया भ्रष्टा ममन्थेर्ष्ययाभिष्टा काननसौरभी सरैवोत्कृष्टाय तस्मै नमः। कैकेयी पतिदत्तयोस्तु वरयोरेकेन राज्यं घनश्रीकेशी भरतस्य यस्य च वने लोकेश्वरस्याठनम् नाकेशेष्टकृतोऽन्यतः कलयितुं नाकेडितस्योद्यता साकेते हतमन्तरा मथितधीरा केन्दुवक्त्रं भजे। शिष्टार्येण मुदागतेन गतितुं भ्रष्टालकामन्तरा विष्टा यस्य गताभिषेककुशलं रुष्टा च कोपालयम्
दुष्टा केकयजा ससान्त्ववचनं पृष्टा नृपेणादरात् तुष्टा प्रारभता प्रियं कथयितुं कष्टात् स रामोऽवतु कामेषु प्रहतेथ केकयसुता कामेन सन्धां नृपे रामेणाकलयत्यसौ वरयुगाच्छ्यामेन वव्रेदया भूमेः पालनमात्मजस्य विपिने भीमे षडष्टौ समाः सोमेनाक्षियुतस्य यस्य वसतिं कामे गतिस्तं विना क्रूरां केकयजागिरं दशरथः नावाचवत् कर्णयोः धीराग्र्योऽपि निशम्य यज्जनयिता पारां च मूर्छां वृशम् घोरां प्राप्य शुचं विलप्य बहुशः स्वराट् सखोऽप्यन्तिके वीराग्र्यो निपपात तच्छरणयो श्रीराघवः सोऽवतु बुद्धः केकयजागिरा वृषमपि क्रुद्धः स्वयं यत्पिता बद्धः सत्यगुणेन नागैव संरुद्धः स्वसन्मन्त्रतः नद्धस्तम्भैव द्विपञ्च बहुतां वृद्धः तदा सान्त्वयत् सिद्धव्यूहनुतः समां रघुपतिः युद्धप्रवीरोऽवतु विष्टायां निशियं दिदृक्षति नृपे क्लिष्टाशये वाक्शरैः दुष्टा केकयजा स्वकार्यनिरता दृष्टा गतं सारथिं शिष्टाचार्यसमीरितं नयपथात् भ्रष्टाब्रवीद्दुर्धिया जुष्टात्राणय राममित्यवतु मां कष्टात् स रामो भवात् मत्याजीपसमोऽथ वीक्ष्य बहिरागत्यावरोधान् नृपान् प्रत्यागत्य तदर्थमेव निकटं क्षित्याधिपस्याद्यतम् स्तुत्यं राममिहानयेति सचिवः सत्यात्तदुक्तोऽगमत् भृत्यार्यस्त्रुजुधीर्यदालयमवत्वत्यादरात् राघवः ताताज्ञां कृतमङ्गलोदयितया सूतात् समाकर्ण्य सञ्जातानन्दभरोनुजेन मिलितः प्रीतात्मना यः पुरे स्फीतां राजपते जनैः स्वविषयान् गीतां च शृण्वन् स्तुतिं वीताघः प्रययौ रथेन स महान् सीतापतिः पातु माम् जानक्याः पतिरात्मनस्तुतिमुदासीनः समाकर्णयन् सानन्दैः रचितां जनैः सुबहुतन्मानं यथार्हं ददत् यानस्थः सुमहापथे गृहवरं स्थानं श्रियां यः पितुः पीनस्कन्धयुगो ययौ स भगवान् भूनन्दिनीशोऽवतु नत्वा केकयनन्दिनीं च पितरं मत्वा विषण्णं शुचं धृत्वा यं परिपृष्टवन्तमदया सत्त्वात्मकं साब्रवीत् दत्त्वा ज्यां भरताय रामविपिनं दत्त्वा षडष्टौ समाः कृत्वा मुन्यशनं वसेत्यवतु मां सत्त्वादरात् राघवः श्यामाङ्गो मरणोपमामपि भृशं श्रीमान् समाकर्ण्ययः धीमान् केकयजागिरं सुपरुषां धीमान् समाश्वास्य मे हे मातर्जननीं च भूमितनयां रामां गमिष्येठवीं कामादित्यभिदाय मातुरगमत् धाम आश्रयेतं विभुम् हित्वा तातगृहं विलापमुखरं गत्वा स्वमातुः गृहम् नत्वा तां भरताय राज्यमवदत् दत्त्वा अम्बतातो वने जित्वा क्षणानि वसेति माम् इति धृतिं धृत्वा च येनेरितं श्रुत्वा विललापकोसलसुता सत्त्वादरेणावतु
शोकाद्यो विलपन्तम् आर्तम् अनुजम् चैकान्त दुःखान्ततास्तोकार्तिम् जननीम् सुनीति वचनैः लोकाधिपो सान्त्वयत् राकाचन्द्रमुखम् वितीर्ण विनमत्काकाभयम् भूसुतागा कोकावस्तनकुङ्कुमाङ्कितकरम् कामे गतिस्तम् विनागा एवं मावद लक्ष्मणाद्य कटुको दैवं विजेतुं क्षमः मावज्ञां कुरु शर्मदे गुरुजने भावं ममैवाश्रये हे वत्सानुसराशु यातु मधुना तावत् वनं मानितः यो वन्द्योऽनुजमित्युवाच सशुचं सोऽवत्वलं राघवः वीरं स्वं विनिशम्य धर्म्यम् अमृतासारं वचो लक्ष्मणम् शूरं सम्मद दुःख मध्येगम् इवासारं वदन्तं बहु योरं स्माह रयात् प्रमृज्य तु दृगपूरं निबोधेति मागाम् धीरश्रेष्ठ पितुर्नियोग निरतं सूरप्रभसोऽवतु माता कोसलनन्दिनी स्वविरहात् भीतानुयात्रोद्यतागा ताताज्ञावशगेन येन बहुसा वीतां हसा सान्त्वितागा पूता पुत्र सुमङ्गलाचरण सञ्जाताजरासीदलं शीतांशु प्रतिमाननः स भगवान् सीतापतिर्मे गतिः स्तुत्वा देवमुखान् द्विजेन शिखिनम् हुत्वा च तस्मै धनम् दत्त्वा भूर्यपि कोसलेन्द्रसुतया कृत्वा च रक्षां धृतिम् धृत्वा यः कृतमङ्गलः रघुपतिः नत्वा तां बहिः गत्वा मैथिल नन्दिनी गृहमगात् हित्वा गतिस्तं नमे निर्मत्नं गुणवत्तया जनमनो मर्मस्वमेत्यालयम् धर्मज्ञस्ववनासिकादि कथयन् कर्मस्वपित्राज्ञया शर्म प्रार्थन तत्परे हवसने निर्मत्सरेत्यादि च घर्मस्वान्त उपादिशक्षिति भुवे भर्मद्युतिसोऽवतु रुष्टाकर्ण्यतु सौहृदात् निजपतेः अष्टापदाभावचः शिष्टा किं प्रियभाषसे लघुतया सृष्टास्मि ते भागिनी दिष्टा तस्य ततो वनम् च नय माम् इष्टां भविष्यामि सन्तुष्टा तत्र भुवीति यं जनकजा आचष्ट अवतात् स प्रभुः श्रुत्वा भूतनयानुयानवचनम् मत्वा वनं दुर्गमम् हित्वा तां पुरि गन्तुमिच्छुरटवीं सत्त्वात्मको यः प्रभुः कृत्वा सान्त्वम् अरण्यदोषमखिलम् तत्त्वार्थवेदी अब्रवीत् छित्त्वा संसृतिपाशम् आशु अवतु मां सत्त्वादरात् राघवः दीनाया नयनेन मे वद भरः को नाम शक्तस्य ते दूनां भक्तिमतीं सतीं नयवनं हे नायकेत्यादिकम् पिना सुश्रुति भाषिणीं बहुपराधीनां च यो सान्त्वयत् नानानीति शतैः समां रघुवरः सुनाशुगाभोवतु निन्दन्ति प्रणयादिना जनकजा मन्दस्वरा लिङ्ग्यजा क्रन्दन्ति बहुयाचते स्म वृषम् आनन्दं यदा देशतः विन्दन्ति वसुधा तुमारभतसा बृन्दस्य बुद्ध्यो सदायाम् कुन्दश्रीरदनं भजे रघुवरम् तन्दर्पकोऽद्यद्युतिम्
जात प्रीति रथार्थयन्तमनुजम् भीतं नतं योर्चितं ख्यातं शस्त्रचयं प्रियं गुरुगृहे भ्रातः समाधाय तत् दातव्यं द्रविणं ग्रहीतुमधुना स्फीतं सुयज्ञादि सज्जातं पूतमिहानयेति अमरशात् प्रीतः स रामहावतु कामं लक्ष्मणभूत भूसुरमुखे कामं प्रवर्षञ्जने हेमश्रीक्षिति जात विलसितो शिव प्रभावोऽम्बुदः कामश्री स्त्रिजटाय गोदनमदात् क्षेमप्रदो यः सतां श्रीमत्तत्करदण्डपाततुलितं रामः समां रक्षतु दत्त्वार्तं द्विजमण्डलाय सवधूर्हित्वा तपत्रं गिरः श्रुत्वा यः स्वपराजनस्य विविधाः धृत्वा विकारं पितुः गत्वा सद्म सुमन्त्रमाह च बहिः स्थित्वा गतं मां पुनः नत्वा सूत निवेदयेत्यवतु मां सत्त्वादरात् राघवः भृत्यानीतमुवाचयं सदयितं मत्यां गुरुं सानुजम् कृत्याकृत्यविदं निगृह्य सुतमां क्षित्याधिपत्यं भरे धृत्याद्रागिदमेव मत्प्रियमृतं चित्यादिचालिङ्गयम् सत्यात् भीतमवाप मोहम् अवतात् अत्यादरात् राघवः कोपात् सूतवरेण यत्परहृदा हे पापशीले यशोलोपात्तं जननी चरित्रमशुभं ते पायदं माचरे भूपालस्य न विप्रियं कुरु मनः मनस्तापार्थमित्यादिभिः नापासाभिहितार्जवम् भरतसूस्तापात् स रामोऽवतु अद्धादिश्ये सुमन्त्रमद्य निखिला बद्धादरा सूतसन्नद्धाः राममनुप्रयान्तिति तदा वृद्धाग्रणीर्यत्पिता क्रुद्धां तामवदद्धि केकयसुते सिद्धार्थकोत्ते फले तद्धामेति ममापि यद्रघुपतेः शुद्धाशयस्वोऽवतु तातास्वाद्यनुगैः किमानयतु मे पूतानि चीराण्यभिप्रेतानि क्षितिपेति यत्र वदति प्रीतात्रयाणामपि मातादात् भरतस्य तान्यकरुणा जातातिरोषोरुणात् सीतावल्कधृतिं च यत्कुलगुरुः पातात् स मां राघवः सीतावल्कधृतिं विलोक्य जनता जातामलं धिक्कृतिं स्फीतां स्वस्य निशम्य भूपतिम् अवाग्भूताननं शोकतः माता असून् न शुचात्यजेत् मम यथा ताताभिरक्ष्या तथा सा तावत् भवतेति यः समवदत् पातात् स रामः अनिशम् रामार्थे रथमानयेति सचिवं धीमान् नृपो यत्पिता भूमातुर्ह्यवदद्धि भूषणपटान् हैमांशकोशाधिपं क्षेमार्थं मम मातरः स्मरतयन् मे मागयित्यादि सप्रेमाकर्ण्यवचश्च यस्य रुरुदुः ता मातरः सोवतु ताताम्बे प्रणिपत्य यः सदयितः ज्ञाताध्यरोहत् रथम् वीतादोऽपि च लक्ष्मणः तदनु यत् भ्राता सुमित्रेरितः सीतायै च वितीर्य भूषणपटान् नेता निरुद्धोऽनुगः जाताश्रुः पति यत्पिता आप्तवचनैः पातात् स रामः प्रभुः निर्याते सति सानुजे
सदयिते पुर्याश्च यस्मिन् नृपः पर्याकर्ण्य निशान्तरोदनमभूत् पर्याकुलोलं शुचा पुर्यासन्नथ यद्वियोग भवशुद्धुर्या जनानागराः पर्याप्तं क्षितिजामुकाब्जमधुपः कुर्यात् स रामः शुभम् यानस्य प्रभिजे रजस्य बिभृशं लीनः स्वरूपे शुचः अधीनः केकयनन्दिनीं सतनयां दूनश्च शप्त्वारुषा स्थानं प्राप्य च राममातुः अधिपः दीनः तदा अनेकधा म्लानश्रीः विललाप यज्जनयिता भूनन्दिनीशोऽवतु व्यापन्नं शयने निरीक्ष्य निशि निष्पापं रवेः सन्ततेः दीपं यज्जननी सुतार्तिमथिता भूपं हि बह्वब्रवीत् तापं दुस्सहम् उद्वहं च स्वापं विहायैव दुष्प्रापं पापजनेन तं हृदय भूरूपं भजे राघवम् कान्ता पंक्तिरतस्य दुःखलुलितस्वान्ता तथा सूनुषुक्लान्ता यन्महिमाज्ञया विलपनस्रान्ता समाश्वासिता शांता सिद्धि सुमित्रया बहुविधां तां वदन्त्या गिरं मां तारेश निभाननः रघुपतिः कान्ताकृतिः सोऽवतु शुद्धान् पादचरान् निवर्तन विदौ बद्धाशयान् स्वानुगान् वृद्धान् क्लान्ततरान् समीक्ष्य तुरगा दद्धावरुह्यादरात् श्रद्धावान् तमसां सुमन्दगमनः गा सिद्धाक्षितां योगमत् क्रुद्धाश्रित्पविराट् दशास्य जयसन्नद्धाय तस्मै नमः सायं सन्नियमं विधाय सवधूः तोयं पिबन् सानुजः योऽयं वञ्चयितुं जनं निशि मृतप्रायं प्रसुप्तं रथम् श्रेयस्कृत्वधिरुह्य तां झटिति सध्येयश्च तीर्त्वा नदीं कायश्रीजितनीरदः मनमगात् मेयं स रामः गतिः विष्टायामतनिश्यवीक्षयमलं श्लिष्टाः शुचाः सुप्ततां दुष्टां स्वां निखिला विनिन्द्य बहुशो तुष्टा विलप्य प्रजाः शिष्टास्ताः परितो विचित्य विपिने नष्टायनाः स्वं पुरं भ्रष्टानन्दमगुस्सतूर्णम् अवतात् इष्टार्थदो राघवः कान्तांस्ताननुगम्य यन् स्मृतिलयात् भ्रान्तान् निवृत्तान् शुचान् क्रान्तान् गेहमुपागतान् निजपतीन् श्रान्तान् मुमूर्षून् स्त्रियः क्लान्ता वीक्ष्य विनिन्द्य शोकविवशस्वान्ता विलेपुः गृहम् शान्तात्मा सनता मरा दुरवतान् मान्ताटकाब्दाशुगः गत्वा दूरमथोषसि स्नपनकृत् कृत्वा च सन्ध्यां शुचिं हुत्वात्मस्तुतितातधिकृति युतां श्रुत्वा जनोक्तिं धृतिं धृत्वातीत्य च यः सरित्रयवतः सत्त्वात्मकः कोसलान् स्तुत्वा सारथिना लपन् श्रुतिमगात् सत्त्वाशु रामोऽवतु अद्दादीत्य च कोसलान् सदयितं सिद्धापदाकूलसंवृद्धात्युच्च महेङ्गुदीतरुतले बदादरं यं गुहः अद्धाद्वस्थितमम्बुपं क्षितिशयं शुद्धाशयो पालयत् श्रद्धावान् निशि
सूतलक्ष्मणयुतः क्रुद्धान्तकात् पातु सः वीरं कर्कशपर्णतल्प शयितं शूरं यमार्यं दयागारं वीक्ष्य हि लक्ष्मणस्य निशि दुर्वारं प्रलापं शुचा धीरस्यापि गुहे निशम्य सहसा पारं सृजत्यश्रुणः पुरं सारजने जगाम सुमनः सारः रामोऽवतु प्रीतात्मोषसि सानुजः कृतजटः सूताग्र्यम् आश्वास्य सञ्जाताश्रुं वृषम् आदरात् गुहमसञ्जेता समामन्त्र्य यः नेता तीर्णसुरापगः सदयितः पूतांश्च हत्वा मृगान् गीताख्यः चतुरः वनस्पतिमगात् सीतापतिः सोऽवतु मित्रार्घ्यादि विधाय सायमखिलं तत्राचलायां स्थितः मित्रादीन् प्रति यो विलप्य बहुधा सुत्रामवन्द्याङ्घ्रिकः सत्रातानुजवाक्यतुष्टहृदयः सत्रावनीकन्यया पत्राद्यात्मनि संविवेशशयने मुत्रार्थदं तं भजे प्रातः सावणिजानुगः पतिचरन् पूतं भरद्वाजमुद्भात द्रागविवाद्य सायमवसत् प्रीतश्च यः सत्कृतः जातप्रीतिरुषस्यलं वसतयेः स्पीतं स पृष्टो मुनिः ख्यातं येन च चित्रकूटम् अवदद्गीतः सुरैः सोऽवतु न त्वातोषसि यो मुनिं मनसि तां धृत्वा तदुक्तां श्रुतिं गत्वा सानुज भूसुतोर्यमसुतां स्तुत्वांशुमत्या तरन् स्थित्वा तद्विपिने चचार बहुलान् हत्वा च सायं मृगान् चित्वा संसृतिपाशमाश्ववतु मां मत्वा सदासं विभुः हित्वा सुप्तिमथोत्थितः पतिचलन् स्तुत्वा वनस्य श्रियं गत्वा यः लघुचित्रकूटमचलं नत्वा मुनिं नाकुजं चित्वा दारुकृतेऽनुजेन शिखिनं हुत्वाश्रमे सीतया कृत्वा चारुणि वास्तुशान्तिम् अवसत् भित्त्वा भवं पातु सहाया सूतो यच्छरितान्यवेत्य सुशुचोपेतः गुहेनाभ्यनुज्ञातः अभ्येत्य पुरं निशान्तमपि निर्धूतोत्सवं वीक्ष्य च भीतो वृत्तमुवाच तं नृपतये भूतोपसृष्टो यथा जातो यज्जनको निशम्य तदलं प्रीतोस्तु रामो मयि यत्तातेन विबोधितेन निखिलं तत्तादृशं चोदितः वृत्तान्तं सुतयोः पृथक् च वचनं क्षता स्नुषायापि वृत्ताढ्यो कथयत् सुगब्धि निपतच्चित्ताय तस्मै भजे मत्तानेकपगामिनं रघुपतिं वित्थाधिपादीडितम् प्रायश्चात्र चरं स्थिरं तव पुरे न्यायप्रभो वर्तते प्रायं प्राप्तमिवेति सूतगदितं भूयः समाकर्ण्य तत् सोऽयं यज्जनकः पपात च मृतप्रायः परं मूर्छितः कायश्रीजितनीरदो रघुपतिः श्रेयः सदद्यान्ममे माता यस्य निशम्य भूपवचनं भीता विलापोन्मुखी भूता सारथि सान्त्वितापि बहुधा जाता न सा पूजितात् हा ताता प्रिया राघवा इति विरता
स्फीताश्रुवर्षीक्षणाया भूतावेशयुतेव भूमिपतिता सीतापतिः मेकतीः शोकाद्यज्जननी वनं सह महीतोकानुजाभ्यां गते राकाचन्द्रमुखे तुतोदतनये लोकाधिपं वाच्छरैः पाकारी प्रियकृच्छे यज्जनयिता स्तोकाशुरार्तो स्मरत् शोकामा दुरितं पुरा स्वविहितं नाकालयेड्यं भजे नाकालयेड्यं भजे स्मृत्वा दुष्कृतमात्मनः सति धृतिं हित्वा शिरस्यञ्जलिं कृत्वा प्रार्थयति प्रिये चकितया नत्वा अथ कौसल्यया स्तुत्वास्तं च गते प्रसादितयिने सत्त्वापनिद्रावशं धृत्वा शोकभरं च यज्जनयिता अवतु आशुरामः समाम् ख्यातः षष्ठदिने विबुध्य दुरितं स्फीतं निशीते स्मरन् भीतः तद्विरहाच्च यस्य नितरां जातप्रकम्पो श्रुमान् एतद्दुःखनिदानमात्मजवदं भूतं मुनेर्विस्तरात् तातः प्राहस यस्य कोसलभुवे प्रीतः स रामोऽवतु श्रुत्वा तत्पितरौ प्रिये सुतवधन् कृत्वा विलापं धृतिं मुक्त्वा सून् सुतकारणात् त्वमपि सन्त्यक्त्वा विनश्येरिति सत्त्वाचानुमृतिं शुचा ययतुरित्युक्त्वा प्रियां यत्पिता हित्वा सून् अगमत् दिवं दशरथः सत्त्वाशु रामोऽवतु गीतप्रस्तुतिवाद्यघोषमुखरं प्रातः परेहन्यभूत् स्फीतं यत् शुभवस्तुजालनिबिडीभूतं द्विजाशीर्युतं वीतप्राणमुदीक्ष्ये भूपमबलाजातप्रलापैर्भृशं जातं तत्प्रतिनादी यत् पितृगृहं पूतः स रामोऽवतु यातारं गतनीरमब्धिमिव भूनेतारमालोक्य यन्माता केकयजं निनिन्द भृशम् अप्रीता अलम् अर्थैषिणी वीताभं सचिवैश्च तैलनिहितं भीताविलेपुः स्त्रियः जातास्त्राः परिवार्य यस्य पितरं सीतापतिं तं भजे विष्टायां तु मृकण्डुनन्दनमुखाः इष्टाः क्षपायां दयाश्लिष्टाः प्राहुरराजके जनपदे नष्टाः मुनीन्द्राखिलाः क्लिष्टाश्च स्युरतः कमप्यधिपतिं मुष्टारिमैक्षाकजं शिष्टाग्र्यं कलयेति यत्कुलगुरुं कष्टात् स रामोऽवतु दूता राजविनाश राम विरहा वेतावनुत्वा स्यदोपेताः चानयतेति मंक्षु भरतं मातामहस्यालयात् बीतागेन यदन्भवाय गुरुणा पूतात्मना प्रेरिताः यातास्ते निशि केकयेन्द्रनगरं सीतापतिः सोऽवतु ते यस्याम् अगमन् चराः निशिपुरं गेयस्य तस्यां मुनि ध्येयस्य वरजोऽपि यस्य भरतः सोऽयं सुदुःस्वप्नतः भूयस्वाप्त विनोदितोऽपि बहुधा प्रायः सुशोचे अर्थधीः कायश्रीहसिताम्बुदः सरगुपः अमेयप्रभावः अवतु प्रातर्दूतमुखान् निशम्य सचिवोपेतस्य वाक्यं गुरोः जातस्वान्तरुजा स्वमातृजनकं भीतं समापृच्छ्य सः पूतश्रीभरतोऽनुजेन सह निर्यातश्च यद्भक्तिमान् वीतप्रीतिररं रथेन मयि सुप्रीतः स रामोस्त्वरम्
दासश्री भरतोऽथ यस्य खलु मार्गे सत्तरत्रोषितः व्यासङ्गात् परमष्टमे हनि गतोल्लासः समीक्ष्योषसि त्रासं प्राप्य निरुत्सवं च विधृतायासः पितुः प्रादिशत् वासं द्रागयथा पुरं भुवनभृत् भासं भजे राघवम् क्षित्यध्यक्षमभिक्षे पृच्छति सुते कृत्यज्ञे आर्तेऽत्रयन्नुद्यत्यं तरते च केकयसुता त्वत्यर्थमर्थैषिणी सत्यस्तः प्रवितीर्य राज्यमटवीं स्तुत्यः सलामं नयन् नित्यं तत् विरहात् असूनपि जहौ इत्यब्रवीत् सोऽवतु श्रुत्वा तातमृतिं गतिं च विपिने सत्त्वाधिपत्यं महत् धृत्वा वल्कम् इलासुतानुजयुजः सत्त्वात्मनो यस्य हि कृत्वा मातृविगर्हणानि भरतः स्थित्वा गुहायां गिरेः सत्त्वाग्र्यः प्रणनाद सिंह इव माम् सत्त्वासुरामो वतु कैकेयीं परिनिन्द्य भूरि भरतः शोकेन भूयो रुषा नाकेश प्रणुतस्य यस्य सुमनो लोकेडितस्यानुजः साकेते बहुधा निगद्य भुवि शुश्लोकेड्यशीलोऽपि तद् राकेन्दु प्रतिमाननं हृदय भूतोकेश्वरं तं भजे शुद्धान्तात् भरते विबुध्य विलयत्यद्दा निशम्यागता क्रुद्धा यज्जननी तुतोदतमलं श्रद्धायुतं वाक्छरैः शुद्धात्मा तस यत्परः सपतकृत् बद्धाश्रुवर्षः तया विद्धात्मा परिसान्त्वितः रघुपतिः सिद्धार्थितः सोऽवतु वृत्तं तातमथो वसिष्ठवचना यत्तः सुसंस्कृत्य सद्वृत्तः श्रीभरतः यथा विदिशयच्चित्तः समं मातृभिः तत्तत्कर्म च शास्त्रतः स नियमः अमत्तः चरन् सानुजः कृत्तद्वित्रिरिपुर्दशाहमणयद्धृत्तं भज श्रीपतिं कृत्वा श्राद्धविधिं धनादिभरतः दत्त्वा द्विजेभ्यश्चितां गत्वा वीक्ष्य शुचा त्रयोदश दिने हित्वा धृतिं सानुजः मुक्त्वा श्रूणि यदात्मकः भुवि लुठन् तत्त्वार्थविच्छोत्थितः सत्त्वात्मा जजभू सुमन्त्रवचनैः सत्त्वाशुरामो वतु तुष्टां द्वार्यथमन्तरां निजभटैः दृष्टां च नीतां पुरो दुष्टां लक्ष्मणसोदरेण परितः कृष्टां गृहीत्वा गाकवे कृष्टाङ्गाभरणां समीक्ष्य भुवनानिष्ठां रुषामोमुचत् शिष्टाग्र्यो लघु यद्भयाद्धि भरतः कष्टात् स रामो वतु पूतास्मान् भरत इत्य राज्यमवितुं नेता भवेत्यर्थितः भ्राता यस्य समन्त्रिभिः पुरजनेर्दातारमार्यं जनाः जेतारं दुषतां करोमि विपिनाद्वीताघमानीयतं त्रातारं वैतीरयन्न कृत तान् प्रीतान् स रामो वतु त्रातुं राज्यमथारमात्मपुरमानेतुं यमार्यं वनात् भ्रातुः श्रीभरतस्य कारुततिभिः नेतुर्नियोगात् कृता केतुस्तम्भपताकिकादिलसिता श्रीतुङ्गसौधोज्ज्वला सातु श्रीसरणिर्बभौ भवसरित्सेतुः स रामोऽवतु आजानप्रयतोऽवबुध्य भरतः अव्याजाग्र्यनुत्याह्यहं राजानेति निवर्त्यताम् यमुरुरुग्राजास्य मार्यं स्मरन् भूजानिं च विलप्य देशिकगिरां भोजायताक्षः
महातेजाः प्राप्य सभां रराज पितृवन्मे जानकीशो गतिः तात भ्रातृविधीर्न राज्यवहने जातप्रवृत्तिर्भवे इति एतत् स्वस्य गुरोः निशम्यतु वचः अप्रीतः शुचागर्हयन् पूतस्यानयनाय यस्य भरतः सूतं च मुम्मे रथं स्फीतं सज्जमरं च कुर्विति समुद्गीतः स रामोऽवतु सेनाभिः सचिवैः उषस्यनुगतः नानाविधैः शिल्पिभिः दीनार्त्यं बुधमारुतं यमसुहृत् कीनाशमाश्वग्रजम् मानार्हं भरतो दिदृक्षुः अगमत् यानाग्र्यगः सानुजः शीनाकालय सिन्धुतीरमवतात् सोनाथ बन्धुः प्रभुः तीरस्थः समुदीक्ष्य देवसरितोपारं बलं शङ्कितः सारं पञ्चतरीशतं सह भटैः शूरः सुसन्नह्य च सोरं यस्य गुहः सखैत्य भरतं वीरं बहुपायनैः धीरं नम्र उपाचरच्च वचनैः स्वैरः स रामोऽवतु इष्टश्रीभरतेन यत्प्रियसुहृच्छिष्टं भरद्वाजम् उत्कृष्टं द्रष्टुम् अनूटजायनमसौ पृष्टस्तदेद्यब्रवीत् दुष्टः कच्चित् इतोनया सममहृत्तुष्टम् न सैन्यक्षणात् कष्टं प्राप निशम्य तत् यदनुजः हृष्टः स रामोऽवतु धुर्यां श्रीभरताय लक्ष्मणगतां पर्याप्तभाग्यार्य कैङ्कर्यास्ताम् बहुसान्त्विताय गुह आश्चर्यात् प्रशंस्याब्रवीत् अद्यार्यस्तव सानुजः कृतजटः वर्यापगां तारितः निर्यातः प्रिययेति यत् प्रियसुहृत् कुर्यात् स रामः शुभम् श्रुत्वा दाशगिरं विबुह्य भरतो गत्वाथ बोधं च तम् तत्त्वाभिज्ञमपृच्छदार्यचरितं हित्वा धृतिं यत्सुखम् उक्त्वा सोमवशलादिलक्ष्मणयुतः धृत्वा धनुर्यं निशि छित्त्वा लस्यमरक्षमित्यकथयत् सत्त्वासु रामोऽवतु अद्धाकर्ण्यवचो गुहस्य भरतः शुद्धात्मको यस्य संवृद्धार्तिः शयनादिवीक्ष्य विलपन् विद्धारिरित्यब्रवीत् अद्दाद्य प्रभृति स्थिराशयन सन्नद्धाशयः स्यां जटी श्रद्धावान् वनवल्कलादि भजने बद्धादरः सोऽवतु राजास्योऽव्युषसि प्रबुद्ध्य भरतः राजात्मजः स्वर्धुनीं पूजार्हान् तरिभिर्वलैः सह महातेजाः प्रतीर्याश्रमम् आजानप्रयतोगमत् वरभरद्वाजाश्रमम् यं नवाम्भोजाक्षं पुरमानिनीषुरवतात् श्रीजानकीशः समाम् हृष्टस्तत्र नतोऽन्वयुङ्क्त भरतः शिष्टं मुनिं यत्प्रियम् दुष्टं हृन्न हि कुत्र वर्तत इति स्पष्टं ममार्यो वद तुष्टस्तेन स चित्रकूटमगमत् विष्टं भज स्वस्तमुत्कृष्टं द्रागिति यत्परं भरतम् आचष्टे प्रदद्यात् शुभम् प्रायस्वर्ललनामरादि तपसा श्रेयस्कृदाहूय निर्माय श्रीभरत प्रभोर्बलजुषां भूयश्च तस्यां निशि न्यायस्तस्य चतुर्विधं निरुपमं सोऽयं मुनिर्यत्परो मेयं षड्रसवच्च भोजनमदात् गेयः स रामोऽवतु भ्राता यस्य मुनिं प्रणम्य निशि संजातां प्रशस्योषसि स्फीतातिथ्यकृतिं प्रमोदभरभृच्छेताः त्वनुज्ञाप्य तम् वीतागस्तदुदीरिताध्वनि
చలం ప్రీతాం ప్రకర్షన్ చమూం నేతా పాపరతీరమభ్రసరితః సీతాపతి సోవతు శ్రీమత్ సైన్యమమేయ వీర్యం అసుహృద్భీమం చ గత్వా వనే ధూమం వీక్ష్య నివేదయత్ స భరతో సీమ వ్యవస్థాప్య తత్ కామం యద్విచయే సుమంత్ర గురుయుక్ ప్రేమ ప్రవృత్తో భవత్ రామః సోమ సమాననః కరుణయా క్షేమం స దద్యాన్మమే పూతాఖ్యః వరచిత్రకూట విభవం జాతాదరః స్వాత్మనః సీతాయాశ్చ మనో వినోదన కృతే నేతా భృశం వర్ణయన్ త్రాతా తత్ర తయా సహారమత సాకేతాధికే యశ్చిరం ప్రీతాత్మా రఘునాయకోవతు సమాం వాతాత్మజారాధితః హిత్వా పర్ణకుటీం సమం దయితయా గత్వాథ మందాకినీ స్తుత్వా తద్విభవం సుఖాని నితరాం మత్వా కృతార్థాని యః సత్వాత్మా విజహార విస్మృతపురో ధృత్వా రతిం తద్వనే చిత్వా గమ్మమ భక్తిం అంగ్రియుగళే దత్వా స రామోవతు కామం లాలయతా ప్రియాం నినదముద్దామం విదిత్వా రజస్తోమం వీక్ష్య చ ఏన హేతుకలనే ప్రేమ ప్రణుందోనుజః హేమశ్రీః శృతశాక్యవేక్ష్యే భరతః శ్యామః సమాగచ్చతి శ్రీమన్హన్మి తమిత్యభాషత గుషా రామః సమాం రక్షతు క్రుద్ధః సన్ భరతం నిహంతుం అతిసన్నద్ధః తతో లక్ష్మణః శుద్ధః తద్గుణవర్ణనాదిబిరలం రుద్ధక్రుదాశ్వాసితః రుద్ధస్నేహభరేణ యేన భరతే వృద్ధప్రియేణ క్రియా బద్ధశ్చావరురోహ సాలశిఖరాత్ సిద్ధస్తుతం తం భజే వీరస్వాం ధ్వజినీం నివేశ్య భరతః శూరం నియుజ్యానుజం ధీరం జ్ఞాతివిరన్వితం గుహమపి స్వైరం యదన్వేషణే సారజ్ఞః సచివాదియుక్ చరణతః దూరస్థమగ్నిధ్వజోద్గారం వీక్ష్యవనం వివేశ సుముదోదారః స రామోవతు నేతాంబాజనమానయేతి భరతః త్రాతా నివిష్టే బలే జేతాదిశ్య గురుం విలోక్య ధురిసః భ్రాతాశ్రమేయం శుచా వీతాఘం స జటం పపాత చరణం పూతావనాసాద్యయః జ్ఞాతాతం చ సమీక్ష్య సాశ్రురభవత్ సీతాపతిం తం భజే రాజాస్యం భరతం సవల్కల జటం రాజాత్మజం ప్రేమతః అవ్యాజాత్ కౌపతితం భుజేన సుమహాతేజాః సమారోప్యతం యోజార్చోం కతలేఖిలం చ నయమం భోజాక్షమాలింగ్య సత్ పూజార్హః సమవృచ్చదద్య సవిభుః మే జానకీశో గతిః రామేణోత్తమథో నిశమ్య భగవన్ కామేక్షతిర్ధర్మతః నామేహాసకృదస్య నీతి విరహాత్ భూమేః పతిః త్వత్పితా త్వమేవాస్య దశూన్ స్మరన్ నయమఘా భూమే తిలోదం కురు క్షేమేచ్ఛుశ్చ యమిత్యువాచ భరతః సోమేడితః సోవతు శ్రుత్వా తాతమృతిం యముద్గతకరౌ ధృత్వా నిపత్యక్షితౌ హిత్వా సాశ్రుధృతిం విలప్య బహుధా గత్వా చ మందాకినీం కృత్వా స్నానమతః సపిండముదకం దత్వార్చయత్ స్థండిలే స్థిత్వా నాగరికాన్ యథార్హం అఖిలాన్ భిత్వా భవం సోవతు జ్ఞాతార్థాప్యతే
वन्यपिण्ड निकरां जातार्तिरालोक्य यन्माता साश्रु विलप्य सूनुमुटजे प्रीता विलोक्याभवत् नेतारं च गुरुं प्रसूजनमसज्जेता नमन्यो बभौ गीताख्यो भरतादिभिः परिवृतः सीतापतिं तं भजे पृष्टः स्पृष्टपदाम्बुजोत भरतः स्पष्टं ययाचे सयं मृष्टं राज्यमिदं वहन् जनमिमं तुष्टश्चरक्षे हमान् शिष्टः तद्वचनं निशम्य भरतं हृष्टः तमालिङ्ग्ययः शिष्टं मे पितृवाक्यमिति अवददुत्कृष्टः स रामोऽवतु विष्टायां निशिकाल्य एव भरते अदुष्टाशये पूर्वजं शिष्टाग्र्यं बहु दीनवचनैः भ्रष्टांहसं याचति नष्टाहंकृतियो तुलं बहुविधं मुष्टारिषट्कं वचः तुष्टात्मोत्तरयन् हि मौनमभजत् कष्टात् भवात् सोवतु धीमान् मज्जननीं च तातमथ मां क्षेमं त्रयं गर्हणात् भूमन् पौरजनं प्रसूजनमपि श्रीमन् अवेत्यादिभिः कामं यं भरतेन याचितमपि श्यामं जनाः सुस्थिरं रामं वीक्ष्य मुदं शुचा सममगुः क्षेमं सदद्याद्विभुः भूयः सन् भरतार्थितोऽपि निगमध्ययः स्वरूपो विभुः योऽयं बहु इतिहास सन्नय वचः अमेय प्रभावः वदन् श्रेयस्कृत पितृवाक्यमेव विदुतापायं विधातुं द्वयोः न्याय्यं नो भरतेत्यभाषत घनच्छायः स रामोऽवतु इष्टं वीक्ष्यदिरुत्तरं हि भरतं शिष्टस्तु जाबालिरुत्कृष्टः सन्नपि यन्निवर्तनकृते दुष्टं परं नैकदा स्पष्टं नास्तिकतन्त्रशास्त्रम् अमनामृष्टं ततो वर्णयत् कष्टं मे भवचं निवार्य करुणा सृष्टः स रामोऽवतु श्रुत्वा तस्य मुनेर्वचो धुरिपितुः कृत्वा प्रतिज्ञां नतां नुहुत्वा स्थातुमिहोत्सहे भुवि सतामुक्त्वा धुरीत्यादियः स्मृत्वा तस्य दुरुक्तिमाह परुषं मत्वा सरुष्टं मतं हित्वा तत् यम् असान्त्वयन् मृदुगिरा सत्त्वात्मकः सोऽवतु दायातं नृपते समीक्ष्य रुषितं प्रेयान् गुरु रामते श्रेयानेश मुनिर्निवर्तनकृते न्यायादभून्नस्तिकः जायानेव कुले तव क्षितिपतिः स्थेयां यथासीत् क्रमात् भूयास्त्वं च तथेत्यलं यमवधं श्रेयांसि दद्यात् समे भूयस्तं गुरुमुक्तवन्तमखिलैः गेयप्रतिज्ञः समाधाय प्रत्युपविष्टमाशु भरतं श्रेयस्कृत उत्थाप्ययः नायं धर्म इति ब्रुवन् तमवदन् न्यायस्थितः कारयन् प्रायश्चित्तमुपेह्यरं पुरमिति ध्येयः सतां सोऽवतु श्रुत्वा ज्येष्ठकनिष्ठयोर्षिगणे स्तुत्वा सुवाचो भृशं गत्वा तं भरतं चरे आर्यमतम् इत्युक्त्वा गते तस्य यः दत्त्वा श्रीमणिपादुके च शपथं कृत्वा प्रशस्याखिलान्नत्वा मातृगुरून् अगात् स्वमुटजं सत्त्वात्मकं तं भजे धृत्वा मूर्ध्न्यथ पादुके स भरतः नत्वा प्रयागे मुनिं स्तुत्वा तेन विसर्जितः गुहपुरं गत्वा त्वयोध्यापुरं कृत्वा दृग्विषयं यदीयविरहं स्मृत्वा हि पश्येत्यदो हित्वा भां
व्यथितं सुमन्त्रमवदत् सत्त्वादरेणावतु साकेतं पुरमेत्य यस्य विरहात् शोकेन सम्मूर्छितं लोकेशस्य रथेन तत्र भरतः राकेन्दुवक्त्रो गृहे नाकेशप्रियकारिणः जनयितुः श्रीकेलिहीने निरालोके साश्रुमुखः विवेशधरणी तोकेश्वरः सोऽवतु धन्यः तत्र पुरे निवेश्य जननीः पुण्यं पुरस्कृद्दया खन्यन्तः करणं गुरुं स भरतः मुन्यन्नमश्नन् जटी वन्यं पादुकयोश्च यस्य निखिलो जन्यन्तहर्तुर्भरम् विन्यस्यन्यवसत् पुरात् बहिरतोऽनन्यं समां रक्षतु इष्टः प्रेक्ष्य भयाकुलान् ऋषिगणान् पृष्टस्तु येन प्रभो धृष्टः सोऽत्र तवागम प्रभृतिनो रुष्टः खरो बाधते दुष्टश्चेत्यभिधायतैः कुलपतिः शिष्टः सहादात् तदादिष्टस्तं च नमन्नगात् यौटजं तुष्टः स रामोऽवतु हित्वा हीनमथाचलं तमृषिभिर्गत्वा त्रिधामत्रतं नत्वा यः कृतसत्कृतिः तदुदितं श्रुत्वा अनसूयां प्रति स्तुत्वा प्रेषितवान् प्रियां प्रियवचो धृत्वा नतां यत्प्रियां तत्त्वार्थैः मृदुसा च शिक्षितवती सत्त्वापदः पातु माम् माता बुद्धिमुवाच यां मम शुभां पूतानसूये पुरा सा तावत् कृपयाम्बते मयि न विभूता वदन्त्या इति ख्याता सा वरभूषणादि च ददौ प्रीतासु यद्योषिते सीता यस्य तदग्रहीत् प्रियतमा पातात् स रामः सदा तुष्टाकर्ण्य शिवां स्वयंवरकथाम् इष्टानसूयानयच्छिष्टां भूतनयां हि यन्निकटमुत्कृष्टामलङ्कृत्यतां विष्टायां निशि योगमन् मुनिनुतः दुष्टावृतं काननं हृष्टात्मा रविः अभ्रमण्डलमिवारिष्ठात् स रामोऽवतु भारं हर्तुम् अमित्रवर्गमवनेर्वारं सतां रक्षितुं सारं स्थापयितुं च धर्ममखिलं क्षीरं जटाम् उद्वहन् योरं केकय नन्दिनी प्रियकृते घोरं वनं चागमत् धीरस्यास्य मुदेस्तु मत्कृतिरियं वीरस्य सीतापतेः इति प्रणाम रामायणे अयोध्याकाण्डः समाप्तः।